Hare Krishna. Srimad Bhagavatam, Canto 4, Chapter 9, Text 6 to Text 18. Dhruva Maharaja's prayers. Dhruva Uvacha Yontaf Pravishya Mama Vacha Mimam Prasuptam Sanjeevayati Akhila Shakti Dharaswadhamna Anyamscha Hasta Charana Shravanatvagadin Pranan Namo Bhagavate Purushaya Tubhyam एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषम् सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि त्वद्दत्तया वयुनयेदमचष्ट विश्वम् सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलम् विस्मर्यते कृतविदा कथमार्तबन्धो नूनं विमुष्टमतयस्तव माययाते ये त्वां भवाप्यय विमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं कुणपोपभोग्यम् इच्छन्ति यत्स्पर्शजं विरयेऽपि नृणाम् या निर्वृतिस्तनुभृतां तव पादपद्म ध्यानाद्भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नाथ मा भूत् किं त्वन्तकासि लुलितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहताममलाशयानां येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः तेन स्मरन्ति अतितरां प्रियमीशमत्यम् ये चान्वदः सुतसुहृद्गृहवित्तदाराः ये त्वब्जनाभवदीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः तिर्यङ्नगद्विजसरीसृपदेव दैत्य मत्यादिभिः परिचितं सदसद्विशेषम् रूपं स्थविष्ठमजते महदाद्यनेकम् नातः परं परमवेद्मिनेन यत्र वादः कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगनन्तसखस्तदङ्के यन्नाभिसिन्धुरुहकाञ्चनलोकपद्म गर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवंस्त्ययात्रयधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टास्तितावधिमको व्यतिरिक्त आस्ते यस्मिन् विरुद्धगतयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यम् आनन्दमात्रमविकारमहं प्रपद्ये सत्याशिषो हि भगवंस्तव पादपद्मम् आशीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वाश्रेव वत्सखमनुग्रहकातरोऽस्मान्
हरे कृष्ण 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 हरे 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 राम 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 हरे हरे.